नमः सर्वेभ्यः। अस्य कार्यक्रमस्य आरम्भः ओङ्कारेण कुर्मः। ओङ्कारं त्रिवारं वदामः। ॐ। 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 अग्रे ध्येयमन्त्रं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। उत्तमम्। विश्वसंस्कृतदिनस्य शुभाशयाः। विश्वसंस्कृतदिनस्य सप्ताहं यावत् कार्यक्रमाः भवन्ति। तेषु कार्यक्रमेषु अयं कार्यक्रमः अन्यतमः। अस्मिन् कार्यक्रमे प्रतिमालास्पर्धा भवति। तत्र युवगणानाम् अयं कार्यक्रमः अमेरिकादेशे कावेरी शिबिरम् इति किञ्चन शिबिरं, तस्मात् शिबिरात् युवानः मिलित्वा एतत् आयोजयन्ति एतं कार्यक्रमम् आयोजयन्ति। अस्मिन् कार्यक्रमे गणद्वयं भवति। तत्र गणद्वयस्य नाम वर्णमालवीराः, अपरस्य गणस्य नाम धारणधीराः। स्पर्धायाः नियमाः इत्थं भवन्ति। कस्माच्चित् गणात् काचन वा पद्यं श्रावयति। इदं श्रुत्वा प्रतिपक्षात् कश्चन अनुवर्तनपद्यं वदति। अस्य अनुवर्तनपद्यस्य आदिम अक्षरं पूर्वस्य पद्यस्य अन्तिमस्वरः तत्पूर्वतनव्यञ्जनं वा अथवा तृतीयस्य पादस्य आदिमाक्षरं भवति। एकम् उदाहरणं ददामि। इदं किञ्चन पद्यम्। काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन च मूर्खाणां निद्रया कलहेन वा। एतस्य पद्यस्य अन्तिमः स्वरः आकारः। तत्पूर्वतनव्यञ्जनम् अस्ति वकारः। तृतीयपादस्य आदिमाक्षरमस्ति वकारः। तर्हि अग्रिमपद्यस्य आरम्भः आकारात् अकारः वा, दीर्घस्वरात् वा ह्रस्वस्वरात् वा अथवा वकारात् वा भवति। अवगतम्? तर्हि सम्प्रति गणसदस्यानां नामपरिचयं प्राप्नुमः। आदौ वर्णमाला वीराः इति गणात् तस्य सर्वेषां परिचयं प्राप्नुमः। कृपया एकैकशः स्वपरिचयं कुर्वन्तु। अहं श्रीलक्ष्मीः सेरटोगात। नमस्ते, अहं भार्गवः फ्रीमौण्ट्तः। अहं सौम्या आण्टियोक्तः। अस्तु, धारणधीराः इति गणात् स्वपरिचयं करोतु। अहं नवनीतः एण्टियोक्तः।
अहं गोहितः कुबुटिनोतः। अहं नेहा सैन्हर्जेतः। उत्तमम्। तर्हि प्रतिमालास्पर्धायाः शुभारम्भः भवतु। अहम् एकेन पद्येन आरम्भं करोमि। तदनन्तरं धारणधीराः इति गणात् कश्चन अनुवर्तयतु। अस्तु, पद्यमेवमस्ति। प्रारभ्यते न खलु विघ्नभयेन नीचैः, प्रारभ्य विघ्नविहता विरमन्ति मध्याः, विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, प्रारब्धमुत्तमजनान् परित्यजन्ति। अस्मात् पद्यात् चितानि अक्षराणि भवन्ति। इकारः, तकारः, वकारः वा। अस्तु, तर्हि धारणधीराः इति गणतः कश्चन आरम्भं करोतु। अहं वदामि। तथाभूदस्माकं प्रथममविभिन्नातनुर्यं ततो नु त्वं प्रेयानहमपि हताशा प्रियतमा इदानीं नाथस्त्वं वयमपि कलत्रं किमपरं मयाप्तं प्राणानां कुलिशकठिनानां फलमिदम्। अत्र अकारः दकारः अथवा मकारः, अकारः उत्तमं। दकारः अथवा मकारः। वर्णमालाधीरः। अहं वदामि। द्राक्षाम्लानमुखी जाता शर्करा चाश्मतां गता सुभाषितरसस्याग्रे सुधाभीता दिवङ्गता। तः सकारेण टकारेण अथवा आकारेण वक्तुं शक्यते। धारणधीराः। अस्तु, आकारेण वदामि। आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। अत्र गकारः, एकारः, ककारः वा। वर्णमालवीराः। अहं वक्तुं शक्नोमि। गन्धेन गावः पश्यन्ति वधूः पश्यन्ति ब्राह्मणाः चारैः पश्यन्ति राजानश्चक्षुर्भ्याम् इतरे जनाः। अत्र चकारेण आकारेण अथवा नकारेण उच्यते। अस्तु, अहं चकारेण वदामि। चामरी वामरी भाषा क्वचिदेव वनान्तरे राजते पामरी भाषा सुकरीव गृहे गृहे। अत्र हकारः एकारः रकारः। वर्णमालवीराः। अहम् एकारेण वदामि। एते सत्पुरुषाः परार्थघटकाः स्वार्थान् परित्यज्य ये सामान्यास्तु परार्थमुद्यमभृतः स्वार्थाविरोधेन ये ते मानुषराक्षसाः परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते केन जानीमहे। अत्र हकारः एकारः अथवा तकारेण वक्तुं शक्यते। धारणधीराः। अहं वदामि। त्रपाश्यामं जम्बु स्फुटितहृदयं दाडिमफलं सशूलं सन्धत्ते हृदयमतिमानेन पनसम् अभूदन्तस्तोऽयं तरुशिरसिजं लाङ्गलिफलं समायाते चूते जगति फलराजे रसमये। अत्र एकारः यकारः अथवा सकारः। अग्रे अस्तु, वर्णमाला। अहं यकारेण वदामि। यथा चित्तं तथा वाचः यथा वाचस्तथा क्रिया चित्ते वाचि क्रियायां च
महतामेकरूपता। अत्र चकारेण तकारेण अथवा आकारेण। अस्तु, अहं तकारेण वदामि। ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं, रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। अत्र तकारः मकारः अकारः अथवा रकारः भवति। वर्णमालवीराः। अहं तकारेण वदामि। हम्म। त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत्, ग्रामं जनपदस्यार्थे आत्मार्थे पृथिवीं त्यजेत्। अत्र गकारेण एकारेण अथवा जकारेण वक्तुं अहं गकारेण वदामि। हम्म। गुकारस्त्वन्धकारो वै ऋकारस्तन्निवर्तयति, अन्धकारनिरोधित्वात् गुरुरित्यभिधीयते। अत्र अकारः तकारः एकारः भवति। हाँ। अहं तकारेण वदामि। हाँ। तीरे तरुण्या वदनं सहासं, नीरे सरोजं च मिलद्विकासम्, आलोक्य धावत्युभयत्र मुग्धा मरन्दलुब्धा लिकिशोरमाला। साधु साधु, अतिरमणीयानि पद्यानि उक्तानि भवद्भिः। अस्तु, आदौ किञ्चित् अङ्कान् पश्यामः, कस्य गणस्य अधिकाः अङ्काः सन्ति इति। अस्तु, समान अङ्काः एव द्वयोः। षडङ्काः वर्णमालावीराणां, धारणधीराणामपि षडेव। तर्हि एतेन प्रथमं चक्रं समापयामः। अधुना द्वितीयं चक्रं प्रविशामः। द्वितीये चक्रे व्यक्तिशः स्पर्धा भवति। अत्रापि सः एव नियमः पाल्यते। तत्पूर्वम् एकैकशः किञ्चित् स्पर्धिनां भागिनां दीर्घपरिचयं प्राप्नुमः। वर्णमालावीरातः सौम्या भगिनी स्वपरिचयं करोतु कृपया। नमो नमः, मम नाम सौम्या। अहं एन्टियाक् मध्ये वसामि। अहं एम्पावर् नाम्ना साफ्ट्वेर् कम्पनी मध्ये कार्यं करोमि। ओहो, भवत्याः संस्कृतपरिचयः कदारभ्य अस्ति? वर्षत्रयात् पूर्वः परिचयः अभवत्। उत्तमम् उत्तमम्। अग्रे भार्गव, भवतः स्वपरिचयं किञ्चित् विस्तृतं परिचयं करोतु। नमो नमः। मम नाम भार्गवः। अहं फ्रीमाण्ट् नगरे वसामि। अहम् अस्मिन् वर्षे एव विद्यालयं समापितवान्। अग्रे विश्वविद्यालयं पेन्सेट् विश्वविद्यालयं पश्यामि। ओहो, भवतः संस्कृतपरिचयः कदारभ्य अस्ति? 10 वर्षात् पूर्वम्। ओहो, 10 वर्षेभ्यः भवतः परिचयः। भवान् साफल् अपि पठितवान् वा? आम्, अहं साफल् अपि समापितवान् वर्षत्रयेभ्यः पूर्वं, त्रयात् पूर्वम्। ओहो, एवमेवम्, उत्तमम्। अग्रे श्रीलक्ष्मी, भवती स्वपरिचयं करोतु। नमः सर्वेभ्यः, अहं श्रीलक्ष्मीः। अहं सेरटोगा नगरे वसामि। अहमधुना अस्यां शरदि महाविद्यालये 11 वर्गे पठामि। ओहो, भवती कदारभ्य संस्कृतं पठति? अहं मम बाल्यवयसि 12 वर्षेभ्यः प्राक् आरब्धवती। ओ एवं, भवती तत्र स्वकेन्द्रे कार्यं करोति किम्? आम्, अहं अस्माकं कूपर्टिनो बालकेन्द्रे बालवर्गं पाठयामि। अत्युत्तमम्। अस्तु, धारणधीरा
गणतः नवनीत महोदय भवतः परिचयः करोतु कृपया। नमः सर्वेभ्यः। मम नाम नवनीतः। अहम् एन्टियोक् नगरे निवसामि। अहं सेल्स्फोर्स् संस्थायां तन्त्रज्ञः अस्मि। प्रायः 7 वा 8 वर्षेभ्यः प्राक् संस्कृतभारत्याः सम्पर्कः जातः। अपि च तदारभ्य अहं पठनं कृतवान्। गृहे मम पितुः समीपे अपि पठितवान्। ओहो, बहोः कालात् भवतः पद्येषु रुचिः अस्ति इति दृश्यते। आमां काव्येषु साहित्ये आसक्तिः बहुकालात् एव आसीत्। अत्युत्तमम्। नेहे, भवती स्वपरिचयं करोति? नमस्ते, मम नाम नेहा। अहं सान् होसे नगरतः अस्मि। आम्, मम अहं कूपर्टिनो बालकेन्द्रे पठितवती। इदानीम् अहं संस्कृतं स्वयमेव पठामि, शिबिराणि गच्छामि स्म अपि। तर्हि विश्वविद्यालयं समापितवती भवती? आमां, ग्राजुयेशन् अभवत्। अभवत् वा? तर्हि इदानीं किं करिष्यति अग्रे? इदानीम् अहं आगस्ट् मध्ये मेटा मध्ये साफ्ट्वेर् इंजिनियरिङ्ग् करिष्यामि। ओह, अत्युत्तमम्। अधुना गोहित, भवान् स्वपरिचयं करोतु। नमस्ते, मम नाम गोहितः। अहं कुपर्टिनो नगरतः अस्मि। अहम् इदानीं इलिनोय् अर्बाना शैम्पेन् विश्वविद्यालये पठन् अस्मि। अहं कुपर्टिनो बालकेन्द्रे पठितवान्, अनन्तरं साफल् अपि समाप्तवान्। द्वितीयात् वर्गात् अहं संस्कृतं पठन् अस्मि। ओहो, एवं। विश्वविद्यालये अपि, भवतां विश्वविद्यालये किमपि गणः अस्ति किल, संस्कृतं गणः इति? आमाम्, अहं जनद्वयेन सह अपि कैम्पस् संस्कृतं नेट्वर्क् इति एकं वर्गम् आरब्धं कृतवान्। ओहो, अत्युत्तमं। पश्यन्तु, अस्माकं युवानः कथं भिन्नभिन्नरीत्या संस्कृतकार्यमपि कुर्वन्ति, संस्कृतपद्येषु आसक्तिं प्रदर्शयन्ति। अस्माकं कृते गौरवस्य विषयः। अस्तु, तर्हि द्वितीयं चक्रं प्रति गच्छामः। सः एव नियमः। पुनः केनचित् पद्येन अहम् आरप्स्ये। इदमस्ति। शास्त्रोपस्कृतशब्दसुन्दरगिरः शिष्यप्रदेयागमा विख्याताः कवयो वसन्ति विषये यस्य प्रभोर्निर्धनाः तज्जाड्यं वसुधाधिपस्य कवयो ह्यर्थं विनापीश्वराः कुत्स्यास्युः कुपरीक्षकाः मणयो यैरर्घतः पातिताः। तर्हि अत्र चतुर्थपादस्य अन्तिमस्वरः अकारः। अकारः वा भवतु, तत्पूर्वतनव्यञ्जनमस्ति तकारः। तृतीयस्य पादस्य अपि आरम्भः तकारेण भवति। अतः एतैः अन्यतमम् अक्षरं स्वीकृत्य अग्रे सारम्। अस्तु, आकारेण वदामि। आ, आस्फोटयामास पुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन् निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम्। अत्र अकारः अथवा नकारः अथवा पुनः नकारः एव। केन कया वा अनुवर्त्यते? अस्तु, अहम् अनुवर्तयामि। तकारेण क्षम्यतां, नकारेण वदामि।
न कश्चित् कस्यचित् मित्रं न कश्चित् कस्यचित् रिपुः व्यवहारेण जायन्ते मित्राणि रिपवस्तथा अतः वकारेण खकारेण अथवा आकारेण उत्तमम्। अग्रे केन अनुवर्त्यते? कया वा? अहम् आकारेण वदामि। आम्। आहारनिद्राभयमैथुनानि समानि चैतानि नृणां पशूनां ज्ञानं नराणामधिको विशेषो ज्ञानेन हीनाः पशुभिः समानाः। तत्र ज्ञकारः नकारः अथवा आकारे। अहम् आकारेण वदामि। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्युद्यमसमो बन्धुः कृत्वा यं नावसीदति। नकारः तकारः इकारः भवति। अहं नकारेण वदामि। नमोऽस्तु ते व्यासविशालबुद्धे हुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। अत्र पकारः अकारः अथवा यकारः भवति। अग्रे? अहं पकारेण वदामि। आम्। पद्माकरं दिनकरो विकचीकरोति चन्द्रो विकासयति कैरवचक्रवालम् नाभ्यर्थितो जलधरोऽपि जलं ददाति सन्तः स्वयं परहिते निहिताभियोगाः। गकारः आकारः अथवा जकारः। अस्तु अहं जकारेण वदामि जग्राहपाठ्यं ऋग्वेदात् सामभ्यो गीतमेव च यजुर्वेदादभिनयान् रसान् अथर्वणादपि तत्र यकारः पकारः अथवा इकारः कया केन अनुवर्त्यते? यकारेण वदामि। आम्। यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं सजनोऽन्यसक्तः अस्मत्कृते च परितुष्यति काचिदन्या धिक्ताञ्च तञ्च मदनञ्च इमाञ्च माञ्च। अत्र चकारः अकारः अथवा अकारः पुनः। अस्तु, अहम् अकारेण वदामि। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। अत्र ककारः एकारः अथवा अकारः भवति। अग्रे केन अहं उच्यते? ककारेण वदामि। काते कान्ता कस्ते पुत्रः संसारोऽयमतीव विचित्रः कस्य त्वं कः कुत आयातः तत्त्वं चिन्तय तदिदं भ्रातः। अत्र तकारः अकारः अथवा पुनः ककारः वक्तुं शक्यते। अहं ककारेण वदामि। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुती घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। अत्र घकारः लकारः अकारः। अन्य केन अनुवर्त्यते? अहं लकारेण वदामि। लोभमूलानि पापानि व्याधयो रसमूलकाः स्नेहमूलानि दुःखानि त्रीणि त्यक्त्वा सुखी भवेत्। अत्र वकारः एकारः अथवा सकारः। अग्रे? अहं वदामि सकारेण वदामि। सन्तप्तायसि संस्थितस्य पयसो नामापि न श्रूयते मुक्ताकारतया तदेव नलिनी पत्रस्थितं दृश्यते
अन्तः सागरशुक्तिमध्ये पतितं तन्मौक्तिकं जायते प्रायेणाधममध्यमोत्तमजुषाम् एवं विधं वृत्तयः। एतेन पद्येन वयं द्वितीयं चक्रं समापयामः। आम्, तर्हि अङ्कानां किञ्चित् परिशीलनं कुर्मः वा? आम्, प्रतिजनम् अङ्कद्वयं, तर्हि सर्वेषां 12 अङ्काः। गणशः पश्यामश्चेत् 14 अङ्काः उभयोः गणयोः। इतोपि समानता अस्ति अङ्कानाम्। अनेन वयं तृतीयं घट्टम्, अन्तिमं घट्टं प्रविशामः। किं ते पद्यानाम् अर्थम् अवगच्छन्ति इति अस्मिन् अन्तिमघट्टे पश्यामः। अत्र प्रतिस्पर्धी एकं पद्यं, सुभाषितं, श्लोकं वा चिनोति, श्रावयति, अनन्तरं किञ्चित् तस्य विशदीकरोति। अर्थः कः, केन रचितं वा, कुतः इत्यादिकम्। अस्तु, तर्हि साक्षात् एकैकशः पृच्छामः। आदौ श्रीलक्ष्मी, भवती आरम्भं करोतु। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र इदं पद्यं रघुवंशस्य प्रथमश्लोकः वर्तते। कालिदासेन रचितम् एकं महाकाव्यम्। इदं पद्यं नमस्कारात्मकं मङ्गलाचरणम् अस्ति। अतः पार्वतीं परमेश्वरं च नमस्करोति कालिदासः। सः वाचः अर्थस्य च सम्प्राप्तये अथवा ज्ञानार्थं सः पार्वती परमेश्वरौ जगतः पितरौ, माता च पिता च पितरौ वन्दते सः कालिदासः। वाक् च अर्थौ इव वाक् च अर्थः इव सम्पृक्तौ। अत्र कालिदासः तस्य उपमासामर्थ्यम् अथवा मेटफोर् इत्यस्य सामर्थ्यं प्रदर्शयति। किमर्थं चेत् वाक् पार्वती वाक् स्वरूपं भवति चेत् परमेश्वरः अर्थस्य स्वरूपं भवति। लिङ्गमपि तत्र समानता एव। वाक् अपि स्त्रीलिङ्गशब्दः, पार्वती अपि स्त्रीलिङ्गम्, अर्थः पुल्लिङ्गः, परमेश्वरः अपि पुल्लिङ्गः। ओहो, अतिहृद्यम्। एतत्तु बहु उत्तमरीत्या भवति एतस्य पद्यस्य विशदीकृतवती। श्लाघनीय। आम्, अग्रे गोहिता, भवान् एकं पद्यं श्रावयतु, विशदीकरोतु च। अस्तु। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धां गीतामृतं महत्। एषः भगवद्गीता ध्यानस्य एकः श्लोकः। एषः मधुसूदन सरस्वतिना रचितं श्लोकं। तस्य अर्थः सर्वाः उपनिषदः धेनवः इति, ताभ्यः यः गोपालः दुग्धं स्वीकरोति सः एव भगवान् कृष्णः इति। अर्जुनः धेनूनां वत्सः अस्ति। अनन्तरं वयं सर्वे भक्ताः तं दुग्धं गीतामृतम् इति, अमृतम् इति वयं सर्वे पिबामः इति। ओहो, उत्तमं, सुन्दररीत्या भवान् तस्य विवरणं कृतवान्। एतस्य गीताध्यानश्लोकस्य अत्युत्तमम्। अग्रे सौम्या भगिनी, भवती एकं पद्यं श्रावयति किम्? आं महोदय।
शास्त्राण्यधीत्यापि भवन्ति मूर्खाः यस्तु क्रियावान् पुरुषः स विद्वान् सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। एतत् पद्यं हितोपदेशे अस्ति। यः पुरुषः केवलं शास्त्रं पठित्वा उपविशति सः मूर्खः इति उच्यते। यः पुरुषः शास्त्रस्य प्रयोगं करोति शास्त्रे यदुच्यते तत् कार्यरूपेण अनुसरति सः पुरुषः बुद्धिमान् अस्ति अथवा विद्वान् अस्ति इति उच्यते। यथा औषधस्य चिन्तनेन एव रोगस्य निवारणं न भवति। औषधं स्वीकृत्यं खलु रोगस्य निवारणार्थं अतः एवं केवलं शास्त्रपाण्डित्यं शास्त्रज्ञानं वा न उपयोगाय भवति। एतत् इति पदस्य सारः अस्ति। धन्यवादः। ओहो, अत्याकर्षकम् इदं पद्यं। शास्त्रस्य विषये बहु उत्तमरीत्या भवती तस्य विवरणं कृतवती। अग्रे भार्गव, भवान् एकं पद्यं स्वीकृत्य तस्य विवरणं करोति किम्? ऋकारस्त्वन्धकारश्च ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः। एतत्तु गुरुगीता गुरुगीतातः अस्ति। तस्य अर्थः प्रथमं हुकारस्तु अन्धकारः इति। हुकारः अन्धकारः इति वदति। अनन्तरं ऋकारः तेज उच्यते इति। ऋकारः इत्युक्ते तेजः इति वदति। तर्हि गुकारः अपि च ऋकारः मिलित्वा गुरु इति यत् पदम् अस्ति तत्तु अन्धकारे तेजः अस्ति। अनन्तरम् अज्ञानग्रासकं ब्रह्म। अज्ञानम् इत्युक्ते आङ्ग्लभाषायाम् इग्नोरेन्स् इति वदामः। अज्ञानस्य ग्रासकं गुरुरेव न संशयः इत्युक्ते सः एव गुरुः, तत्र किमपि क्लेशः नास्ति इति। यः अन्धकारे तेजं ददाति सः एव गुरुः, यः अज्ञानग्रासकः अपि अस्ति। ओ, साधु साधु। अतिमनोहरं सुन्दरमपि इदं पद्यं। भवान् अपि उत्तमरीत्या तस्य पद्यस्य विशदीकृतवान्। अग्रे नेह भवती एकं पद्यं श्रावयति किम्? आम्। एतत् एकः सुभाषितमस्ति। न कश्चिदपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि कुर्यात् अद्यैव बुद्धिमान्। अत्र कोऽपि न जानाति श्वः किं भविष्यति, अतः एकः बुद्धिमान् अनन्तरं करोमि इति न कृत्वा प्रोक्रास्टिनेशन् न कृत्वा अद्य एव कार्यं समापयति। उत्तमं। सुन्दररीत्या भवती तस्य विवरणं कृतवती। आकर्षकं पद्यम्। अस्माकं सर्वेषां कृते कश्चन विषयः, सर्वैः आचरणीयः विषयः। अग्रे नवनीत महोदय, भवान् पद्यं श्रावयति किम्? आम्। एतत् पद्यं भर्तृहरेः वैराग्यशतकात् उद्धृतमस्ति। वयमिह परितुष्टाः वल्कलैस्त्वं दुकूलैः सम इह परितोषो निर्विशेषो विशेषः स तु भवति दरिद्रो यस्य तृष्णा विशाला मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। अत्र भर्तृहरिः कमपि उद्दिश्य वदति। अत्र वयमिह परितुष्टाः वल्कलैः त्वं दुकूलैः। अहं तु वल्करं
धरामि इत्युक्ते अल्पार्घं वस्त्रं धरामि। भवान् तु अथवा त्वं तु दुकूलं धरति, महार्हं वस्त्रं धरति, तथापि आवयोः मनसि सन्तोषः तु समानः। समयः परितोषो निर्विशेषो विशेषः। यद्यपि अहम् अल्पार्घं वस्त्रं धरामि, भवान् तु महार्घं वस्त्रं धरति, अस्माकं आवयोः सन्तोषे भेदः नास्ति। अनन्तरं स तु भवति दरिद्रो यस्य तृष्णा विशाला। यस्य मनसि आशाः बह्व्यः सन्ति सः दरिद्रः इति उच्यते। आशादुःखस्य कारणम् इति उच्यते खलु, तस्मिन् विचारक्रमे आगच्छति। स तु भवति दरिद्रो यस्य तृष्णा विशाला, मनसि च परितुष्टे कोऽर्थवान् को दरिद्रः। यस्य मनसि सन्तोषः अस्ति चेत् दरिद्रतायाः प्रश्नः अपि न उदेति। सन्तोषः तु समानम् इति। ओहो, आह्लादकरम् इदं पद्यं। सुन्दररीत्या भवान् तस्य विवरणं कृतवान्। तर्हि उत्तमम्। एतेन सुन्दरसुभाषितेन अस्माकं कार्यक्रमस्य समाप्तिः भवति। पादौ एते युवानः श्लाघनीयाः। तेषु अधिकपक्षजनाः अमेरिकादेशे लब्धजन्माः। पश्यन्तु कथं सार्थं पद्यानि श्रावयन्ति। एतैः वयं सर्वे अपि प्रेरिताः। अन्यान् बालान् जनांश्च अपि प्रेरयामः। अधुना मङ्गलश्लोकेन अस्य समाप्तिः भवतु। मङ्गलश्लोकं वदामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तः शान्तः शान्तिः। धन्यवादाः। धन्यवादः।